उत्कण्ठादशकं चिन्नस्वर्णवीन्दचिक्कण्णरुचिं स्मेरां वयस्सन्दितो रम्यां रक्तसुचीनपट्टवसनां वेषेण विभ्राजिताम् उद्गूर्णाच्चितिकण्ठपिञ्चविलसद्वेणीं मुकुन्दं मनाक् पश्यन्तीं नयनाञ्चलेन मुदितां राधां कदाहं भजे यस्याः कान्ततनूल्लसत्परिमलेनाकृष्ट उच्चैः स्फुरर् गोपीवृन्दमुखारविन्द मधुतत्प्रीत्या दयन्नप्यदः मुच्चन्वर्त्मने बम्भ्रमीति मदतो गोविन्दभृङ्गसतां वृन्दारण्यवरेण्यकल्पतलिकां राधां कदाहं भजे श्रीमत्कुण्डतटी कुटुम्बभवने क्रीडाकलानां गुरुं तल्पे मञ्जुलमल्लिकोमलदलैः क्लुप्ते मुहुर्माधवं जित्वा मानिनमक्षसङ्गरविधौ स्मित्वा दृगन्तोत्सवैर्युज्जानां हसितुं सखीं परमहो राधां कदाहं भजे रासे प्रेमरसेन कृष्णविदुना सार्धं सखीभिवृतां भावैरष्टभिरेव सात्विकतरैर्लास्यं रसैस्तस्त्वनीं वीणा वेणुमृदङ्गकिङ्किणिचलन् मञ्जीरचूडोच्छल द्वानैः स्वीतसुगीतमञ्जुनितरां राधां कदाहं भजे उद्दामस्मरकेलिसङ्गरभरे कामं वनान्तःकले कृष्णेनाङ्गितपीनपर्वतकुचद्वन्द्वां नखैरस्रकैः तद्दर्पेण तथा मुदोद्वरमुहो तं विद्वमाकुर्वतीं दूरे स्वालिकुलैः कृताशिषमहो राधां कदाहं भजे मित्राणां निकरैर्वृतेन हरिणा स्वैरं गिरिद्रान्त्रिके शुल्कादानमिषेण वर्त्मने हठाद्यम्बेन रुद्धाञ्चलां सार्धं स्मेरसखीभिरुद्धरगिरां भङ्गां क्षिपन्तीं रुषा भूधर्पैर्विलसच्चकोरनयनां राधां कदाहं भजे पारावारविहारकौतुकमनपूरेण कंसारिणां स्वारे मानसजाह्यवीजलभरे तर्यां सौमुत्थापितां जीर्णानौर्मम चेत्कललेदति मिषाच्छायाद्वितीयां मुदा पारे खण्डितकञ्चुलीं धृतकुचां राधां कदाहं भजे जलकेलिलोलुपमनः पूरे निधागोद्गमे स्वेलीलम्पटमानसाभिरमितः सायं सखीभिवृतां गोविन्दं सरसि प्रियेत्र सलिलक्रीडाविदग्धं कनैः सिञ्चन्तीं जलयन्त्रकेन पयसां राधां कदाहं भजे वासन्ती कुसुमोत्करेण परितः सौरभ्यविस्तारिणा स्वेनालङ्कृतिसज्जयेन बहुधा विर्भावितेन स्फुटन् सोत्कम्पं पुलगोद्गमैर्मुरभिधा द्राग्भूषिताङ्गीं क्रमैर्मोदेनाश्रुभरैः प्लुतां पुलकितां राधां कदाहं भजे प्राणेभ्योऽप्यधिकप्रिया मुररिपोर्या हन्त यस्या अपि स्वीयप्राणपरार्धतोऽपि दयितास्तत् पादरेणोः कणाः धन्यां तां जगतीत्रये परिलसज्जङ्गालकीर्तिं हरेः प्रेष्ठावर्गशिरोग्रभूषणमणिं राधां कदाहं भजे उत्कण्ठादशकस्तवेन नितरां नव्येन दिव्यैः स्वरैर्वृन्दारणय महेन्द्रपट्टमहिषीं यः स्तौति सम्यक् सुधीः तस्मै प्राणसमागुणा नुरसनात् सज्ज हर्षोत्सवैः कृष्णो नर्गमभीष्टरत्नमचिरादेतत्स्फुटं यच्छति इति श्रीरघुनाथदास गोस्वामी विरचित स्तवावल्यात् उत्कण्ठादशकं सम्पूर्णम्।